श्री गुरुभ्यो नमः। गुरुभ्यस्तत्गुरुभ्यश्च नमो वाकमधीमहे वृणीमहे च तत्राद्यौ दंपती जगतां पति। नमस्कारः। अहं न्यायसिद्धाञ्जने नित्यविभूतिविषये किञ्चित् निरूपयामि। ईश्वरस्य नित्यानां मुक्तात्मनां च भोगभूमित्वेन एषा विभूतिः निरूपिता। भगवतः वासस्थानत्वेन निर्णीता एषा श्रीवैकुण्ठ अयोध्यादिनाम्ना व्यवहृता। आदित्यवर्णं तमसः परस्तात् इति प्रकृतेः परस्तात् विद्यमाने लोके आदित्य इव दिव्यमङ्गलविग्रहयुक्तः भगवान् विराजते। क्षयं तमस्य रजसः पराके इति रजसः अर्थात् रजोगुणात् प्रकृतेः उपरि वसन्तम् इति श्रुतिः वर्णयति। एवं परमव्योमशब्देनापि व्यवह्रियते। योऽस्याध्यक्षः परमे व्योमन् इति परमाकाशस्य अध्यक्षः परमपुरुषः विराजते। सहस्रस्थूणे विमिते दृढे उग्र इति मण्टपः अपि तत्र सहस्रस्तम्भयुक्तः वर्तते इत्युक्तम्। तत्र भगवान् आस्ते इति मण्टपस्य वर्णना कृता। तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः इति नित्यात्मानः अनिमीलितलोचनाः सन्तः सदा भगवन्तं पश्यन्तः रक्षन्ति। भगवन्तमेव ते तावत् रक्षन्ति इति हेतोः तत्र नित्यात्मनामपि स्थानं नित्यविभूतिः इति वक्तुं शक्यते। तदेव परमपदशब्देन उच्यते। तर्हि स च मुक्तः यथा सर्पः त्वचा विनिर्मुक्तः नूतनत्वचायुक्तो भवति तदा मुक्तः अपि नाम संसारात् मुक्तः यः वर्तते सः ब्रह्मालङ्कारयुक्तः पार्षदसहायेन वैकुण्ठम् आप्नोति इति मुक्तानां गम्यत्वेन एषा विभूतिः निरूपिता वर्तते। तत्र तद्विष्णोः परमं पदम् इत्युक्तं किल। तत्र षष्ठ्या विष्णोः इत्यत्र षष्ठ्या विष्णु भिन्नत्वम् अस्याः प्रतीयते इत्युक्तं। तर्हि कठोपनिषदि अपि विज्ञानसारथिर्यस्तु मनः प्रग्रहवान् नरः सोत्फनः परमाप्नोति इति श्रूयते। संसारमार्गात् पारभूतः अयं लोकः इत्यनेन ज्ञायते स्पष्टं। तर्हि तत्र गमनानन्तरं पुनः आवृत्तिः नाम पुनरागमनं जायते वा इत्युक्तौ संसारपदवीं नाप्नोति इत्युक्तं। तर्हि एवं रूपेण गीतायामपि स्पष्टमुच्यते। मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः इत्युक्तं। तर्हि यः भगवन्तम् इत्युक्तौ भगवत्स्थानमाप्नोति सः न पुनरावर्तते इत्युक्तम्। अस्माकम् उपनिषदि अपि वाक्यं वर्तते न च पुनरावर्तते न च पुनरावर्तते इत्युक्तं। नाम सखल्वेवं वर्तयन् यावदायुषं ब्रह्मलोकमभिसंवत्यते न पुनरावर्तते न च पुनरावर्तते इति। एवं रूपेण श्रुतिस्मृतिवचोभिः शाश्वतस्थानत्वेन नित्यमुक्त ईश्वरभोग्यत्वेन सा नित्यविभूतिः निरूपिता इति तत्र अस्ति इति सुष्ठु समर्थ्यते ग्रन्थे। अस्तु ततः पश्चात् एतादृशनित्यविभूतेः लक्षणं किमस्ति। नित्यविभूतिः अस्ति इत्यत्र प्रमाणं दर्शितं। तादृशनित्यविभूतेः लक्षणं किमस्ति इत्युक्ते तत्र लक्षणचतुष्टयम् उक्तं। प्रथमं लक्षणं भवति त्रिगुणद्रव्यातिरिक्तत्वे सति सत्वगुणवत्वम् इति नित्यविभूतेः लक्षणम् उक्तं। नित्यविभूतौ त्रिगुणद्रव्यातिरिक्तत्वं वर्तते। नाम सत्व रजस्तमो रूप गुणेभ्यः भिन्नत्वं नाम भिन्ना भवति नित्यविभूतिः इति कृत्वा त्रिगुणद्रव्यातिरिक्तत्वं वर्तते। पुनश्च सत्वगुणवत्वं वर्तते इति हेतोः समन्वयः भवति नित्यविभूतौ। नाम शुद्धसत्वम् इति उच्यते। नाम मिश्रसत्वं नास्ति, केवलं शुद्धसत्वमेव वर्तते नित्यविभूतौ इत्याशयः। अधुना दलसार्थक्यं पश्यामश्चेत्
केवलं त्रिगुणद्रव्यातिरिक्तत्वमेव भवतु लक्षणम् इत्युक्ते तत्र मिश्रसत्त्वे तावत् कदाचित् रजस्सत्त्वे अभिभूय तमः, कदाचित् रजस्तमसि अभिभूय सत्त्वं, पुनः तमस्सत्त्वे अभिभूय रजः इति एवं रूपेण तत्र अस्माकं लीलाविभूतौ तावत् वर्तते। अतः प्रकृतौ अतिव्याप्तिवारणाय त्रिगुणद्रव्यातिरिक्तत्वम् इति दलस्य निवेशः कृतः। नाम केवलसत्त्वगुणवत्वम् इत्येव लक्षणमुच्यते चेत् प्रकृतिमादाय लक्षणे अतिव्याप्तिः, तद्वारणाय त्रिगुणद्रव्यातिरिक्तत्वम् इत्युक्तं। त्रिगुणद्रव्यातिरिक्तत्वं प्रकृतौ नास्ति इति कृत्वा अतिव्याप्तिर्वार्यते। तर्हि केवल त्रिगुणद्रव्यातिरिक्तत्वमेव भवतु लक्षणम् इत्युक्तं चेत् त्रिगुणद्रव्यातिरिक्तो भवति जीवः इति कृत्वा त्रिगुणद्रव्यातिरिक्तत्वं लक्षणं नित्यविभूतेः उक्तं चेत् जीवमादाय अतिव्याप्तिः प्रसजति, तद्वारणाय केवलसत्त्वगुणवत्वम् इत्युक्तं। सत्त्वगुणवत्वं जीवे केवलसत्त्वगुणवत्वं नास्ति इति हेतोः अतिव्याप्तिर्वार्यते इत्युक्तम्। अतः एषा विभूतिः स्वयं प्रकाशते दीप इव इत्युक्तम्। अतः द्वितीयं लक्षणमुक्तं स्वयं प्रकाशत्वे सति सत्त्ववत्वम् इति द्वितीयं लक्षणमुक्तं नित्यविभूतेः। अतः अत्र जीवः अपि स्वयं प्रकाशः इति कृत्वा स्वयं प्रकाशत्वम् इत्येतावन्मात्रं लक्षणमुच्यते चेत् जीवमादाय अतिव्याप्तिः प्रसजति इति हेतोः सत्त्ववत्वम् इति निविष्टम्। सत्त्ववत्वं जीवे नास्ति इति कृत्वा केवलसत्त्ववत्वं जीवे नास्ति इति कृत्वा अतिव्याप्तिर्वार्यते इत्युक्तं। पुनः तृतीयलक्षणमुच्यते, नाम एवं स्वयं प्रकाशत्वे सति सत्त्ववत्वम् इत्येतावन्मात्रमुच्यते चेदपि जीवमादाय अतिव्याप्तिः प्रसजतीति हेतोः पुनः तृतीयं लक्षणं निरूप्यते इत्युक्तं। नाम तमोर्हितत्वे सति सत्त्ववत्वम् इति लक्षणमुक्तं। तर्हि तृतीयलक्षणस्य समन्वयः नित्यविभूतौ भवति, तमोरहितत्वे सति सत्त्ववत्वं नित्यविभूतौ अस्ति। पुनः चतुर्थं लक्षणमुच्यते निःशेष अविद्या निवृत्तिदेश विजातीय अन्यत्वम् इति चतुर्थं लक्षणमुक्तं। नाम यत्र गमनानन्तरं मुक्तः अमानवकरस्पर्शात् अविद्यमानतः संपूर्णतया मुक्तो भवति, नाम तत्र अविद्या नाम का इति प्रश्नः उदेति। नाम अविद्यातः सम्पूर्णः मुक्तो भवति इत्युक्तौ विशेषणज्ञानविधया अत्र अविद्या नाम का इत्यवगन्तव्या। अविद्या कर्मसंज्ञान्या तृतीया शक्तिरिष्यते, यया क्षेत्रज्ञशक्तिः सा वेष्टिता नृपसर्वगा संसार तापान् अखिलान् अवाप्नोत्यति सन्ततान् इत्युक्तम्। एवं अविद्यारूप कर्मबन्धात् विनिर्मुक्तः यत्र भवति सदेशः नित्यविभूतिदेशः इत्युच्यते। एषः प्रकृतिविसजातीयः भवति, अविद्या निवृत्तिरूपदेश सजातीयः भवति इति हेतोः अत्र केवल सत्त्वगुणमयी नाम एषा विभूतिः भवति। नाम सत्त्वगुणस्य प्राचुर्यं वर्तते। पूर्वमुक्तं लीलाविभूतो केवल सत्त्वगुणः नास्ति, मिश्रसत्त्वं वर्तते। तर्हि अत्र नित्यविभूतौ तावत् शुद्धसत्त्वं वर्तते। तत्र स च देशः तादृशदेशः इति कृत्वा निःशेष अविद्या निवृत्तिदेश विजातीय अन्यत्वम् इति यल्लक्षणं वर्तते तादृशलक्षणस्य समन्वयः अपि अत्र भवति। एवम् अतिव्याप्ति अव्याप्ति असम्भवदोषरहितम् असाधारणं लक्षणचतुष्टयं नित्यविभूतेः सुष्ठु निरूपितं भवति ग्रन्थकारेण। तर्हि एषा विभूतिः अचेतना वर्तते, पुनश्च स्वयं प्रकाशा वर्तते इत्युक्तं। तर्हि ईश्वरभिन्ना इयं विभूतिः इति कृत्वा, नाम इयं विभूतिः ईश्वरभिन्ना पुनश्च अचेतना वर्तते। तर्हि चेतनत्वे नाम यदि जीवे वा उत ईश्वरे वा नाम अन्तर्भावयितुं न शक्यते। तर्हि अतः अन्तर्भावयितुं नार्ह, अन्तर्भावयितुं यदि अर्ह तर्हि तथा वक्तुं न शक्यते। तर्हि जीवे नाम चेतनत्ववान् यः जीवः, चेतनत्ववान् ईश्वरः तत्र अन्तर्भावयितुं न शक्यते इति कृत्वा अतः अचेतना वर्तते इत्युक्तं। तर्हि शास्त्रेषु इयं
आनन्दमयत्वेन ज्ञानस्वरूपत्वेन च कीर्तिता वर्तते, तस्मात् स्वयं प्रकाशः इत्युक्तं। तत्र आनन्दो नाम परमानन्दः इत्यर्थः। आनन्दं नाम तं लोकं परमानन्दलक्षणम् इति परमानन्दत्वे प्रमाणं निरूपयन्ति। श्रियः तथा परमात्मनश्च इयं नित्यविभूतिः उत्तम सुखानुभवस्थानम् इति सुष्ठुग्रन्थे निरूप्यते। ज्ञान शक्ति बल ऐश्वर्य वीर्य तेजोरूप षड्गुणाः अस्मात् स्थानात् भगवतः प्रसरन्ति इत्यपि निरूपितम्। पुनश्च स्वेच्छया ईश्वरः तान् गुणान् सर्वान् अपि प्रकटयति इत्यपि निरूप्यते। आनन्दमयत्वं तथा स्वयं प्रकाशत्वं च एतस्याः विभूतेः सम्भवति इति कृत्वा रहस्य आम्नाय ब्राह्मणेपि इत्थं प्रतिवचनानि तत्र सुष्ठु तत्र निरूपितानि भवन्ति। तर्हि केचन प्रश्नाः तत्र उच्यन्ते। के ते इत्युक्ते भगवान् किमात्मकः इति प्रश्नः। तर्हि भगवान् ज्ञानात्मकः। तर्हि भगवतः व्यक्तिः किमात्मिका इति प्रश्ने दिव्यमङ्गलविग्रहात्मिका व्यक्तिः इति। पुनः तत् दिव्यमङ्गलविग्रहस्य ज्ञानात्मकत्वात् तद्व्यतिरिक्त नित्यविभूतेरपि ज्ञानात्मकत्वं वर्तते। नाम तादृश दिव्यमङ्गलविग्रहः पुरुषः यस्मिन् स्थाने वर्तते तस्यापि ज्ञानात्मकत्वं सिद्ध्यति इत्युक्तं। ज्ञानात्मकत्वं तावत् स्वयं प्रकाशत्वमेव आत्मनः इत्युक्ते ज्ञानात्मकत्वं यथा स्वयं प्रकाशत्वं नाम दिव्यमङ्गलविग्रहस्य ज्ञानात्मकत्वम् इत्युक्तं किल। अतः ज्ञानात्मकत्वं तद्द्रव्यात्मिकायाः नित्यविभूतेरपि ज्ञानात्मकत्वं सिद्ध्यति इति निरूपितं। तर्हि ज्ञानात्मकत्वं तु स्वयं प्रकाशत्वमेव आत्मनः यथा वा सविषयकज्ञानकर्तृत्वम् एवम् एतस्याः अपि भवितुमर्हति। तर्हि दृष्टान्तं प्रदर्शयन्ति। घटमहं जानामि इति खलु प्रतीतिः वर्तते इति निरूपयन्ति। पुनश्च अत्र धर्मभूतज्ञानद्वारा विषयाणां ग्राहकत्वं यथा जीवस्य तद्वत् परस्मै भासमानत्वरूपस्वयं प्रकाशत्वं नित्यविभूतेः वर्तते इति निरूपितं। नाम धर्मभूतज्ञानं स्वयं प्रकाशत्वं तथात्वेपि ज्ञानेच्छाप्रयत्नानां कर्ता न भवति अयं जीवः, अपि तु ज्ञानेच्छाप्रयत्नानां कर्ता न भवति नाम इयं विभूतिः, अपि तु आत्मा एव कर्ता। एवं नित्यविभूतिरपि कर्ता न भवितुमर्हति। यथा नाम परमात्मनः कर्तृत्वं सिद्ध्यति तथा अस्याः नित्यविभूतेः कर्तृत्वं तावत् न सिद्ध्यति। तथा नाम ईश्वर नित्यात्मनः तथा च मुक्तात्मनां प्रति एषा विभूतिः भासते। अतः धर्मभूतज्ञानद्वारा एव धर्मभूतज्ञाने एव पराक्त्वं सुपपन्नं भवति इति सुष्ठु निरूपितं वर्तते। पुनश्च सुषुप्त्यादि अवस्थासु अपि धर्मभूतज्ञानं न प्रकाशते। एवं एषा नित्यविभूतिरपि बद्धावस्थायाम् आत्मनः न प्रकाशते। पुनश्च नित्यानाम् ईश्वरस्य च मुक्तानां नित्यानाम् ईश्वरस्य च ज्ञानं यद्यपि विभु अनपेक्षयैव स्वयं प्रकाशते नित्यविभूतिः। तथा च नित्यविभूतिः अचेतना स्वयं प्रकाशा च इति सिद्ध्यति। एवम् उक्त्वा नित्यविभूतेः अचेतनत्वं स्वयं प्रकाशत्वं च सिद्ध्यति इति उक्त्वा विरमामि।